ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्वित्पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु आर्ह्यप्रकरणे भवामः। तत्रापि तद्धितेषु ठञाधिकारस्य आर्ह्यप्रकरणे भवामः। प्रकरणस्यास्य प्रथमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तत्र सर्वादौ अधिकारसूत्रं पठितं प्राग्वतेष्ठञ् इति। तेन सूत्रेण उक्तं यत् तत्र तेन तुल्यं क्रिया चेद्वतिः इति वतिं वक्ष्यति। नाम वति इति प्रत्ययः अग्रे वक्ष्यते। एवं खलु। तस्मात् पूर्वं ततः प्राक् ठञधिः क्रियते इति तस्य अर्थः दृष्टः। तदनन्तरम् आर्हादुगोपुच्छसङ्ख्यापरिमाणात् ठक् इति सूत्रम् अस्माभिः पठितं। तस्य अर्थः दृष्टः यत् तदर्हति इत्येतद् अभिव्याप्य ठञधिकारमध्ये ठञोपवादः ठगधिः क्रियते गोपुच्छादीन् वर्जयित्वा। नाम गोपुच्छादीन् शब्दान् वर्जयित्वा तदर्हति अर्थात् त्रिषष्टेः सूत्रात् पूर्वं त्रिषष्टितमात् सूत्रात् पूर्वं तत्र ठञ् न भवति, परन्तु ठञः अपवादः ठक् भवति। परन्तु गोपुच्छादीन् नाम गोपुच्छसङ्ख्यापरिमाणवाचकाः, नाम गोपुच्छशब्दः संख्यावाचकशब्दः परिमाणवाचकश्च यः शब्दः तान् शब्दान् विहाय इत्यर्थः। समीचीनम्। इत्यपि एकप्रकारकः अधिकारः एव। एवं खलु। यथा ठगधिः क्रियते इत्युक्तम् अपवादत्वेन प्रवर्तते। एषः ठञः अपवादत्वेन प्रवर्तते। ततः तत्र असमासे निष्कादिभ्यः इति सूत्रम् अग्रिमम् अस्माभिः पठितं। तत्र उक्तम् आर्हाद् इत्येतत् तेन क्रीतम् इति यावत् सप्तदशसूत्र्याम् अनुवर्तते। नाम आर्हादुगोपुच्छसङ्ख्यापरिमाणाठक् इत्यतः कथयति निष्कादिभ्यः असमासे ठक् स्यात् आर्हीयेषु अर्थेषु इति च तस्य सूत्रार्थः तत्र उक्तः, अस्माभिः दृष्टः। समीचीनम्। तेन क्रीतम् इति तु 37 सूत्रं भवति। ततः पूर्वं कथयति आर्हाद् इत्येतत् तेन क्रीतम् इति यावत् सप्तदशसूत्र्याम् अनुवर्तते। एवं किल। 37 न, परन्तु 37तमं सूत्रम् इदं भवति। एवं खलु। तेन क्रीतम् इति अस्मिन्नेव पादे। अयञ्च तदेव तत्र पञ्चमाध्यायस्य प्रथमपादस्य प्रसङ्गः एषः भवति। आम्, 37तमं सूत्रमेव तद् भवति। मम कश्चन भ्रमः जातः आसीत्, सः वारितः मया। आम्, ततः तदेव तत्र नैष्किकम् इति रूपम् उदाहृतं। समासे तु नैष्किकं न, ठञ् एव भवति इत्युक्तम्। अतः ठञ् सति तत्र उत्तरपदादिवृद्ध्यर्थं सूत्रमग्रे अस्माभिः आरब्धं। परिमाणान्तस्या संज्ञा षाणयोः इति। तेन च तत्र उक्तं यत् उत्तरपदवृद्धिः स्यात् ङीदादौ, नाम ङीदादयः प्रत्ययाः यदा परतः भवन्ति तदा।
कस्य परिमाणान्तः यः शब्दः तस्य तस्य भवति, परन्तु असंज्ञाषाणयोः इति। नाम संज्ञा तत्र न गम्यमाना स्यात्, अपि च शाणशब्दान्तता च तस्य शब्दस्य न स्यात् इति तस्य अर्थः दृष्टः। रूपं तत्र साधितं परमनैष्किकः इति। उत्तरपदादिवृद्धिरेव अत्र कृता, नाम आदिवृद्धिं प्रबाध्य एषा उत्तरपदादिवृद्धिः अस्माभिः दृष्टा इति। तत्रोक्तं यत् असंज्ञा इति किम्? अग्रे उक्तं पञ्चकपालाः परिमाणम् अस्य इति पाञ्चकपालिकम् इत्युक्तम्। अत्र संज्ञा गम्यमाना भवति इति कृत्वा उत्तरपदादिवृद्धिर्न भवति, अपि तु पूर्वपदादिवृद्धिरेव भवति इति भावः। समीचीनं। ततश्च अग्रे तत्र उक्तं तदस्य परिमाणम् इति ठञ्, नाम एतेन ठञ् भवति क्व पाञ्चकपालिकम् इत्यत्र। ततः परतः वस्तुतः अत्र शाण इत्यस्य निषेधः न दृश्यते, अतः तस्य प्रत्युदाहरणम् अस्माभिः तत्र काशिकायामपि द्रष्टुं शक्यते। तत्रोक्तं द्वाभ्यां शाणाभ्यां क्रीतं द्वैशाणं, त्रिभिः शाणैः क्रीतं त्रैशाणम् इति। तदेव तत्र त्रि इति पूर्वपदं भवति, उत्तरपदं शाण इति भवति। तत्र अणिपरतः तदेव नाम पूर्वपदादिवृद्धिरेव भवति, उत्तरपदादिवृद्धिः न भवति इति। यद्यपि परिमाणान्तता तत्रापि गम्यते, तथापि पूर्वपदादिवृद्धिरेव भवति, उत्तरपदादिवृद्धिस्तु न भवति। अतः त्रैशाणं द्वैशाणम् इत्यादीनि एव रूपाणि तत्र सिद्ध्यन्ति इति भावः। ततः तत्र विशेषः कश्चन पठितः। को विशेषः इति चेत् तत्रोक्तम् असमासग्रहणं ज्ञापकं भवति इतः प्राक् तदन्तविधिः इति। नाम असमासे निष्कादिभ्यः इत्यत्र असमासग्रहणसामर्थ्यात् इदं ज्ञायते यत् इतः पूर्वं तदन्तविधिः भवति इति। तेन सुगव्यम् इत्यादीनि रूपाणि सिद्ध्यन्ति। इतः पूर्वं नाम पञ्चमाध्यायस्य आरम्भात् इत्यर्थः। अतः तेन सुगव्यं शोभनागौः इत्यत्र सुगो इति शब्दात् उगवादिभ्यो यत् इत्यनेन सूत्रेण यत् प्रत्ययः सम्भवति। एवं खलु? अन्यथा प्रत्ययविधौ प्रतिषेधः। एवं खलु? समासप्रत्ययविधौ तु तदन्तविधेः निषेधः उच्यते स्म। अतएव सूत्रनडशब्दात् फक् न भवति, अथवा नडादेव फक् भवति, परन्तु प्रकृते असमासे इति ग्रहणसामर्थ्यात् तत्र पञ्चमाध्यायस्य आरम्भात् एतावत् पर्यन्तं तदन्तेभ्यः अपि प्रत्ययाः भवन्ति इत्युच्यते। सम्यक्। अत एव तत्र उगवादिभ्यो इत्यनेन सुगो इति गोशब्दान्तादपि यत् प्रत्ययः सिद्ध्यति, सुगव्यम् इति रूपं सिद्ध्यति इति एतावन्तः विषयाः अस्माभिः गतपाठे पठिताः। अयञ्च पाठः अस्माकं आर्हीयप्रकरणस्य ठञधिकारे तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्य प्रथमः पाठः आसीत्। अधुना तावत् तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य द्वितीयः पाठः तत्र भवति आरब्धः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः अपि एवमेव आसीत्, नाम सुगव्यम् इति शब्दसम्बद्धः एव आसीत्। सुशोभनागौः सुगौः न पूजनाति निषेधात् गोरतद्धितुलुकि इति न टच् उगवादिभ्यो इति गोशब्दाद्यत् इति। तत्र अन्यदपि उदाहरणं, नाम तदन्तात् अपि तद्धितप्रत्ययस्य प्रकृते पञ्चमाध्याये इतः आरभ्य असमासे इति सूत्रं, नाम पञ्चमाध्यायस्य प्रथमसूत्रात् अथवा द्वितीयसूत्रात् आरभ्य एतावत् पर्यन्तं, नाम असमासे निष्कादिभ्यः इति सूत्रं यावत् तत्र
एकम् उदाहरणं तु उदाहृतं, द्वितीयम् उदाहरणम् अधुना उदाह्रियमाणं वर्तते, नाम तदन्तेभ्योऽपि भवति प्रत्ययः इति। यवापूप्यम् इत्यादि मूले उक्तं खलु। तत्र यवानाम् अपूपः, यवापूपः, एवं किल। तत्र आम्, यवापूपेन क्रीतम् इति खलु विग्रहः अत्र ज्ञेयः। यतः प्राक्रीताच्छः इति तत्र पूर्वमेव उच्यते। अथवा प्रकृते अर्थः कः स्वीकर्तव्यः इति द्रष्टव्यं। यतोहि तत्र उगवादिभ्यो यत् एवं प्राक्रीताच्छः इति उच्यते खलु। नैव, तर्हि तेन क्रीतमिति प्राक्, तत्र तु मर्यादा वर्तते। तेन क्रीतम् इत्यतः पूर्वं, तर्हि यवापूपाय हितम् इति वा अर्थः तत्र ग्राह्यः। अतः यवापूप इत्यस्मात् शब्दात् अपि तत्र यत् प्रत्ययः भवितुम् अर्हति, केन, विभाषा हविरपूपादिभ्यः इत्यनेन। अन्यथा अपूपशब्दादेव भवति स्म। इदानीम् अपूपान्तात् यवापूप इति शब्दादपि सः यत् प्रत्ययः भवितुम् अर्हति स च सिद्धान्तः असमासे निष्कादिभ्यः इत्यत्र असमासे इति पदेन अस्माकं कृते ज्ञाप्यते। अन्यथा असमासे इति ग्रहणमेव व्यर्थं स्यात् खलु इति भावः। समीचीनम्। अग्रे अत्र इदानीं विशिष्टाः विचाराः वर्तन्ते। अग्रे वार्तिकम् एकं पठनीयं वर्तते, परन्तु तस्य वार्तिकस्य पठनात् पूर्वं काचिदानुपूर्विः व्याख्यात्रा उच्यमाना वर्तते अग्रिमे विचारे प्रवेशाय। कथयति, ननु असमासग्रहणात् ज्ञापकात्, एवं खलु, इतः ऊर्ध्वम् अपि तदन्तविधिः किन्न स्यात् वा न वा। नाम असमासे निष्कादिभ्यः इत्यत्र इतः पूर्वमेव तदन्तविधिः स्वीक्रियमाणः वर्तते, इतः ऊर्ध्वं तदन्तविधिः किन्न स्यात्। कथयति, ततश्च परमपारायणं वर्तयति इत्यत्र पारायण चान्द्रायणं वर्तयति इति ठञ् स्यात्, एवं खलु। नाम परमपारायण इति शब्दादपि ठञ् प्रत्ययः स्यात्। अपि च तत्र इदमपि अत्र ज्ञेयम् आवश्यकम् अस्ति यत् पारायण तुरायण चान्द्रायणम् इति सूत्रं क्व वर्तते इति चेत् अस्मिन्नेव पञ्चमाध्यायस्य प्रथमपादस्य एव द्विसप्ततितमं सूत्रम् इदं भवति। किम्? पारायण तुरायण चान्द्रायणं वर्तयति इति। सम्यक् तदेव। ततश्च परमपारायणं वर्तयति इति पारायण तुरायण चान्द्रायणं वर्तयति ठञ् स्यात्। नाम तेन अपि अत्र, नाम परमपारायणशब्दादपि अत्र ठञ् इति प्रत्ययः स्यात्। सः अपेक्षितः वा न वा अपेक्षितः इति अग्रे ज्ञास्यते। अग्रिमवार्तिकं यद्वर्तते तस्य पठनेन ज्ञास्यते। अतः तत्र कथयति, पारायण तुरायण चान्द्रायणम् एवं तदुक्तम्। इत ऊर्ध्वं त्विति मूले पश्यन्तु। इत ऊर्ध्वं तु नाम इतः कुतः, असमासे निष्कादिभ्यः इति सूत्रात् ऊर्ध्वं तु। व्याख्याता कथयति, वार्तिकमिदं मूले पश्यन्तु। संख्यापूर्वपदानां तदन्तग्रहणं प्राग्वतेरिष्यते, तच्चालुकी इत्यपि अग्रे वर्तते। सम्यक्। आदौ वार्तिकस्य पदच्छेदं पश्यन्तु। संख्यापूर्वपदानां, संख्या च
नैव संख्यापूर्वपदं येषां ते संख्यापूर्वपदाः तेषां संख्यापूर्वपदानाम् अथवा संख्यापूर्वपदानां तत्र संख्यापूर्वपदानां संख्यापूर्वपदं येषां तानि संख्यापूर्वपदानि इत्यपि भवितुम् अर्हन्ति तानि शब्दस्वरूपाणि इत्यर्थः तदन्तग्रहणं तदन्तस्य ग्रहणं तदन्तग्रहणं सः अन्ते यस्य सः तदन्तः तस्य ग्रहणं तदन्तग्रहणं प्राग्वतेः प्राग् इति अव्ययं वर्तते वतेः इति तदेव तेन तुल्यं क्रिया चेद्वतिः इत्यत्र तस्य सूत्रस्य एकदेशस्य वति इत्यस्य पञ्चम्यन्तं रूपं भवति इष्यते संख्यापूर्वपदानां तदन्तग्रहणं तेन तुल्यं क्रिया चेद्वतिः इत्यतः पूर्वम् एव इष्यते तच्चालुकी इत्यपि उक्तं परन्तु प्राग्वतेरिष्यते इति एतावतः एव भागस्य विषये व्याख्यात्रा किमपि उक्तं पश्यन्तु वार्तिकमिदम् अग्रे कथयति नन्वेवम् अपि द्विषूर्पेण क्रीतम् इत्यर्थे द्विषूर्पशब्दान्तादपि द्विषूर्प इति शब्दान्तात् अपि शूर्पादन्यतरस्याम् इति ऐ स्यात् अनेन सूत्रेण ऐ प्रत्ययः स्यात् इत्यत आह तच्चालुकी इति तद् च अलुकि एव नाम वार्तिकेन यः अर्थः उच्यमानः वर्तते वार्तिकेन यत् कार्यम् उच्यमानं वर्तते तद् अलुकि सति एव यदि प्रत्ययस्य क्वचित् लुक् जातः वर्तते तर्हि तत्र इदं कार्यं न भवति इति भावः तत्र इदं कार्यं प्रवृत्तं न भवति अलुकि सति एव इदं कार्यं किं संख्यापूर्वपदानां तदन्तग्रहणं यद् वर्तते तद् अलुकि सति एव भवति लुकि सति न भवति इति भावः तच्च अग्रे यानि उदाहरणानि अत्र द्रष्टव्यानि वर्तन्ते तेषु एव भवतां सूक्ष्मतया स्पष्टता भविष्यति समीचीनम् कथयति नाम अर्थं कथयति न इदानीं समष्टिगतम् अर्थम् अर्थात् समग्रम् अर्थम् अत्र कथयन् अस्ति अग्रे किं कथयति इतः ऊर्ध्वं नाम कुतः ऊर्ध्वम् असमासे निष्कादिभ्यः इति सूत्रात् ऊर्ध्वं संख्यापूर्वपदानाम् एवं खलु तदन्तग्रहणम् इति तदन्तग्रहणं भवति इति यदुक्तम् इति यत् प्रतिपादितं वार्तिकेन यदुच्यते वा तद्धितलुकि सति न भवति इत्यर्थः नाम यदि तद्धितप्रत्ययस्य लुक् प्रत्ययः जायमानः भवति तदा इदं तदन्तग्रहणं न भवति इत्यर्थः इति अर्थः अस्य वार्तिकस्य भवति इति सम्यक् कथयति इदमपि वार्तिकमेव नाम वार्तिकद्वयस्य प्रायः समाहारत्वेन उच्यमानं वर्तते वा इति भाति नैव इत ऊर्ध्वन्त्विति इतः एव वस्तुतः वार्तिकम् आरब्धमिदं कुतः इत ऊर्ध्वन्त्विति अपि च तच्चालुकी इत्यपि वार्तिकमेव वर्तते इत ऊर्ध्वं तु संख्यापूर्वपदानां तदन्तग्रहणं प्राग्वतेरिष्यते इति वस्तुतः अत्र एकं वार्तिकं भवति अतः तत्र तन्नाम प्रकृते इदं वर्तते खलु इत ऊर्ध्वं तु वस्तुतः एतावान् अंशः वार्तिके नान्तर्भवेत् इति चिन्त्यते आं तर्हि अस्तु अस्ति तु इदं वार्तिकमेव नाम संख्यापूर्वपदानां तदन्तग्रहणं प्राग्वतेरिष्यते तच्चालुकी इति वार्तिकद्वयस्य एकवार्तिकत्वेन निर्देशः कृतः अस्ति इति भाति व्याख्यातुः व्यवहारं दृष्ट्वा यतः तेन तत्र उक्तमेव यत् नाम पूर्वमपि सः एकवारम् उक्तवान् वार्तिकमिदं पुनः वदन् अस्ति इदमपि वार्तिकमेव इति समीचीनम् एवम्
अग्रे किं कथयति तत् पश्यामः। ततः पूर्वम् अत्र उदाहरणं वर्तते, तद् उदाहरणद्वयं यद् वर्तते तत् साधयामः वयम्। अतः मूले किम् उदाहरणं ददाति तत् पश्यामः। मूले उदाहरणं दत्तं वर्तते पारायणिकः इति, अपि च द्वैपारायणिकः इत्यपि रूपं साधयिष्यते। तत्र पारायणं वर्तयति इति पठितमेव खलु उपरि। तस्मात् तदेव पारायणतुरायणचान्द्रायणं वर्तयति इत्यस्मिन् अर्थे ठञ् इति प्रत्ययः भवति। पारायण ठञ्, ठञः इकादेशः, पारायण इक, एवं खलु पर्जन्यवल्लक्षणप्रत्ययादिवृद्धिः भवति, पारायणिक इति रूपं सिद्धं भवति। तर्हि प्रकृते यथा पारायणशब्दात् ठञ् प्रत्ययः प्रवृत्तः तद्वत् द्विपारायण इति शब्दादपि ठञ् प्रत्ययः भवितुम् अर्हति। द्विपारायण इति शब्दः अत्र तदन्तः वर्तते, एवं किल। अतः तदन्तात् द्विपारायणशब्दादपि तत्र प्रत्ययः भवितुम् अर्हति। यतः वार्तिकेन किम् उक्तं नाम इत ऊर्ध्वं तु नाम असमासे निष्कादिभ्यः सङ्ख्यापूर्वपदानां द्विपारायण इति शब्दः सङ्ख्यापूर्वपदत्वं भजते, एवं खलु। तदन्तग्रहणम् इष्यते तच्चालुकि नाम तत्र तस्य अलुक् न जायमानः स्यात्, तद्धितप्रत्ययस्य अलुक् न जायमानः स्यात्, अलुकि सत्येव इति भावः। अतः तत्र पारायण इक, पारायणिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पारायणिकः इत्येव रूपं तत्र सिद्धं भवति इति भावः। सम्यक्। तर्हि अग्रे एवं प्रत्युदाहरणं दीयते। मूले पश्यन्तु, अलुकि इति किं नाम लुकि सत्येव भवति तदन्तग्रहणं, तत्रापि सङ्ख्यापूर्वपदानाम् एव न तु अन्येषाम् इति समर्थव्यम्। इतः ऊर्ध्वं सङ्ख्यापूर्वपदानाम् एव भवति। पूर्वं तु केषाञ्चनपि भवितुमर्हति। पञ्चमाध्यायस्य प्रथमपादादारभ्य असमासे निष्कादिभ्यः इति सूत्रं यावत्तु केषाञ्चनपि भवितुमर्हति। ये विधयः पठिताः, येभ्यः शब्देभ्यः ये प्रत्ययाः विहिताः तदन्तेभ्योऽपि ते प्रत्ययाः भवितुम् अर्हन्ति। परन्तु इतः ऊर्ध्वं तु सङ्ख्यापूर्वपदानामेव तदन्तग्रहणं भविष्यति इति स्मर्तव्यं। तत्रापि अलुकि सत्येव, यदि तद्धितप्रत्ययस्य लुक् जातः अस्ति तर्हि न इत्यपि उच्यते। समीचीनम्। अतः तत्र प्रत्युदाह्रियते अलुकि इति किं मूले पश्यन्तु। द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं, द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं, द्विशूर्पेण क्रीते द्विशूर्पादै इति मा भूत्, किन्तु ठञ् एव इति खलु। अतः द्विशौर्पिकम् इति रूपं भवति। सम्यक्। अग्रे कथयति पश्यन्तु, व्याख्यातारम् अनुसरन्तु। तद्धितार्थ इति द्विगुरयं क्व तत्र द्वाभ्यां शूर्पाभ्यां क्रीतं तद्धितार्थोत्तरपदसमाहारे च इत्यनेन सूत्रेण अत्र द्विगुः प्रत्ययो भवति, क्षन्तव्यः द्विगुसमासो भवति। तद्धितार्थद्विगुः एषः। कथयति तद्धित प्रकृतिभूतशब्दः न लुगन्तः इति। प्रकृते तद्धितप्रकृतिभूतशब्दः यः वर्तते कः, द्विशूर्प इति। नाम तद्धितप्रत्ययस्य कृते प्रकृतिभूतः यः शब्दः, नाम यस्याः प्रकृतेः अत्र तद्धितप्रत्ययः भवति अथवा भविष्यति, एवं खलु। सः न लुगन्तः, सः लुगन्तः नास्ति। समीचीनम्। अग्रे कथयति अतः सङ्ख्यापूर्वपदात् शूर्पान्तात् तस्मात्, एवं खलु। नाम सङ्ख्यापूर्वपदत्वं कस्य, द्विशूर्प इत्यस्य वर्तते खलु। तस्मात् शूर्पादयन्यतरस्याम् इत्यस्य इति प्राप्तस्य अयः, नाम इत्यनेन यः ऐं प्रत्ययः प्राप्तः भवति, ठञः
वा इति प्राप्तस्य अयः ठयः वा अध्यर्थपूर्वदिगोर्लुकसंज्ञायाम् इति लुक् इत्यनेन सूत्रेण विकल्पेन लुक् भवति इति भावः। इति प्राप्तस्य अयः यः ठञ्, अयः स्थाने यः प्राप्तः ठञ् तस्य, तो प्राप्तस्य अयः स्थाने यः ठञ् तस्य वा अर्थात् वा विकल्पेन अध्यर्थपूर्वदिगोर्लुकसंज्ञायाम् इत्यनेन लुक् भवति। अतः द्विषूर्प इति शब्दः लुगन्तः, द्विषूर्पशब्दः प्रकृते लुगन्तो भवति, लुक् तस्य अन्ते भवति इति। एवं खलु? अतः कथयति ततश्च तस्मात् क्रीते, नाम तस्मात् लुगन्तात् क्रीतार्थे, नाम द्विषूर्पशब्दात् क्रीतार्थे शूर्पादयन्यतरस्याम् इत्यनेन सूत्रेण तत्र तस्मात् क्रीते अर्थे शूर्पादयन्यतरस्याम् इत्यनेन सूत्रेण ठञ् प्रत्ययः न भवति इति। एवं खलु? तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। शूर्पादयन्यतरस्याम्, शूर्पशब्दस्य परिमाणवाचित्वात् ठञ् प्राप्ते तदपवादः ऐं पक्षे विधीयते। पक्षे ठञ् इति विकल्पेन तेन ऐं अपि च ठञ्। आमामां तत्र पूर्वं या पङ्क्तिः उक्ता, नाम अत्रत्यस्य विचारस्य अवगमनाय शूर्पादयन्यतरस्याम् इत्यस्य सूत्रस्य जागरूकतया विमर्शः कर्तव्यः भवति। तेन सूत्रेण किम् उच्यते इति। तेन अयः ठञ् इति न उच्यते, ऐं अपि उच्यते, ठञ् अपि उच्यते। अतः एषा पङ्क्तिः इतः पुनः द्रष्टव्या, इतः पुनः विचार्यतां द्विषूर्पमिति। किं कथयति? तद्धितार्थिति द्विगुरयं कः? द्वाभ्यां शूर्पाभ्यां गृहीतं द्विषूर्पम् इति। तत्र उच्यते तद्धितप्रकृतिभूतशब्दः न लुगन्तः इति। तद्धितस्य प्रकृतिभूतः शब्दः यः वर्तते सः लुगन्तः नास्ति। तद्धितस्य प्रकृतिभूतः शब्दः कः वर्तते? द्विषूर्प इति खलु? यथा पूर्वस्यां शालायां भव पौरुशालः, तत्र पूर्वशाला इति प्रकृतिः भवति, तदनन्तरं तत्र तद्धितप्रत्ययः भवति। तद्वत् प्रकृते अपि तद्धितप्रकृतिभूतः यः शब्दः अत्र वर्तते द्विशब्दः सः लुगन्तः नास्ति। अतः कथयति अग्रे सङ्ख्यापूर्वदात्, नाम शूर्पादयन्यतरस्यां, शूर्पशब्दात् ऐ अपि च ठञ् उक्तः, परन्तु स एव शूर्पः यदि तदन्तः भवति, अर्थात् तस्य पूर्वपदं सङ्ख्यापदं यदि भवति उच्यते। अतः सङ्ख्यापूर्वपदात् शूर्पान्तात् अस्मात्, नाम द्विषूर्प इत्यस्मात् शब्दात् शूर्पादयन्यतरस्याम् इति प्राप्तस्य अयः ठञः वा, नाम ऐं प्रत्ययस्य ऐं प्रत्ययोपि प्राप्तः भवति, ठञ् प्रत्ययोपि प्राप्तः भवति। कुतः? यथा ऐ अपि तेन विधीयते, ठञ् अपि तेन विधीयते। अध्यर्थ इति लुक्, नाम अध्यर्थपूर्वदिगोर्लुकसंज्ञायाम् इत्यनेन सूत्रेण लुक् भवति। सम्यक्। अतः प्रकृते द्विषूर्पशब्दः लुगन्तः जायते। समीचीनं। द्विषूर्पशब्दः लुगन्तः जायते। ततः कथयति ततश्च तस्मात् क्रीते अर्थे, नाम द्विषूर्प इति शब्दः यदा सम्पन्नः तत्र द्विगुसमासपक्षे, तस्मात् क्रीते अर्थे शूर्पादयन्यतरस्याम् इति न भवति। नाम शूर्पादयन्यतरस्याम् इति तत्र न भवति। कुतः? तद अग्रे कथयन् अस्ति। लुकि सति तदन्तग्रहणभावादित्यर्थः। नाम तत्र शूर्पादयन्यतरस्याम् इत्यनेन यः ऐ अथवा ठञ् विहितः तस्य लुक् भवति। एवं खलु? लुगन्तात् पुनः तत्र शूर्पादयन्यतरस्याम् इत्यनेन क्रीते अर्थे, तेन क्रीतम् इत्यस्मिन् अर्थे, एवं खलु? पुनः ठञ् तत्र तस्य सूत्रस्य प्रवृत्तिः न भवति। नाम शूर्पान्तात् प्रवृत्तिः न भवति। शूर्पशब्दात् तु भवत्येव, शूर्पान्तात् प्रवृत्तिः न भवति। यतः तत्र अध्यर्थपूर्वदिगोर्लुकसंज्ञायाम् इति अग्रे पठिष्यते, तेन सूत्रेण तत्र लुक् कृतः भवति। अतः अग्रे कथयति द्विषौर्पिकम् इति। मूले पश्यन्तु। द्विषौर्पिकम्
मूले उक्तं खलु द्विषूर्पेण क्रियते शूर्पादञ् इति मा भूत् किन्तु ठञ् तत्र तेन क्रीतम् इत्यनेन औत्सर्गिकः ठञ् एव भविष्यति प्राग्वतेष्ठञ् इत्यनेन तदेव कथयति तेन क्रीतम् इति ठञ् परिमाणान्तस्या संज्ञाषाणयोः इति उत्तरपदवृद्धिः नाम ठञ् परतः उत्तरपदवृद्धिः भविष्यति अतः द्विषौर्पिकम् इति रूपं तत्र सेत्स्यति ठञ् परतः कथयति अस्य ठञो लुक् न भवति तस्य द्विगुनिमित्तत्वाभावात् प्रकृते यः ठञ् विहितः वर्तते तत्र द्विषूर्प इति शब्दात् तस्य द्विगुनिमित्तकत्वं न भवति एवं खलु तत्र समासान्तरं वर्तते तत्र द्व्यधिकः शूर्पः इति वा उत्तरपदलोपः वा आश्रयणीयः अत एव द्विगुत्वं न भवति खलु अन्यथा कथम् अन्यथा द्विगुत्वं भवत्येव अथवा द्विसहितः शूर्पः इति वा अथवा द्विसङ्ख्याकः शूर्पः इति वा इति एवं किमपि कश्चन तत्र उत्तरपदलोपः आश्रयणीयः अत एव द्विगुत्वं न भवति अत एव च तत्र अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम् इत्यनेन सूत्रेण लुगपि न भवति इति भावः अतः ठञ् एव भवति तत्र नाम तत्र लुकि सति तु तत्र औत्सर्गिकः ठञ् तेन क्रीतम् इत्यनेन सः ठञ् एव भवति अतः द्विषौर्पिकम् इत्येव तत्र रूपं तदन्तात् भवति यद्यपि तत्र ऐ प्रत्ययः कृतश्चेदपि आम् ऐ यदि तर्हि तु आमां चेदपि द्विषौर्पिकम् इति भवितुम् अर्हति परन्तु स्वरे विशेषः भविष्यति खलु यथा उत्तरपदवृद्धिस्तु परिमाणान्तस्या संज्ञाषाणयोः इत्यनेन एव कर्तव्या वर्तते खलु किञ्चित् अत्र विचारः एषः भ्रामयति इति मम भाति यतः व्याख्यात्रा यदुक्तं खलु नाम अस्य ठञः अस्य नामकस्य द्विषूर्प इत्यस्य ठञः लुक् तु न भवति कुतः तस्य द्विगुनिमित्तकत्वाभावात् नाम तस्य द्विगुनिमित्तकत्वं न वर्तते अपि च क्रीतान्तार्थात् अत्र तेन क्रीतम् इत्यस्मिन् अर्थे क्रीतप्रत्ययः उच्यमानः वर्तते इत्यपि अस्ति खलु मूलेपि पश्यन्तु द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पम् इति साधितं तत्र अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम् इत्यनेन शूर्पादेन्यत्रस्याम् इत्यनेन यः ऐं विहितः यः ठञ् विहितः तयोः द्वयोः लोपः भवति द्विशूर्पम् इति रूपं सिद्धं भवति एवं खलु तदनन्तरं पुनः नाम द्विशूर्प इति शब्दः लुगन्तः यः वर्तते तस्मात् पुनः अत्र तेन क्रीतम् इत्यस्मिन् अर्थे तेनैव सूत्रेण शूर्पादेन्यत्रस्याम् इत्यनेन एव सूत्रेण ठञ् न भवति इत्युच्यते नाम ऐ अपि च ठञ् न भवति इत्युच्यते कुतः तस्य द्विषूर्प इति शब्दस्य लुगन्तत्वात् अलुकि एव तदन्तात् प्रत्ययः भवति इत्युच्यते परन्तु केवलः ठञ् एव भवति इति उच्यते केवलः एव ठञ् नाम तर्हि सः तु एतेन साधितः खलु तेन क्रीतम् इत्यनेन वा न वा अपि च तेन क्रीतमपि ठञधिकारे एव खलु अन्तर्भवति अतः पूर्वं तत्र उक्तम् आर्हादिति तेन क्रीतम् इति यावत् सप्तदशसूत्र्याम् अनुवर्तते इति अपि च ठञधिकारे प्राग्वतेष्ठञ् इति इत्यस्मिन् अपि तेन क्रीतमिति अन्तर्भवत्येव खलु 37 सूत्रं तद्भवति एवं खलु अतः तेन क्रीतम् इत्यनेन तु यदा उच्यमानं नाम ठञ् यदा उच्यमानः वर्तते तत्र तु लुग् न भवति इति तर्कः तत्र दत्तः कुतः द्विगुनिमित्तकत्वं न भवति नाम तत्र पूर्वं द्विशूर्प इति
द्विगुसमासे कर्तव्ये अथवा द्विगुसमासे तद्धिते नाम तत्र तद्धिते चिकीर्षिते तत्र समाहारद्विगुः यः उच्यते तद्धितार्थोत्तरपदसमाहारे च तत्र ऐठयोः अर्थः सम्पन्नः एव भवति खलु। पूर्वमेव तत्र ऐठयोः अर्थः उपस्थितः भवति खलु। तेन क्रीतार्थः उपस्थितः एव भवति खलु। यद्यपि तत्र शूर्पादयन्नतरस्याम् इत्यनेन ऐ अपि च ठञ् विधीयते इति भवति इति अङ्गीकुर्मः। वा न वा? तथापि तत्र यदि एकवारम् अत्र ऐ लुप्तः ठञ् लुप्तः इति यदि स्यात् तर्हि तत्र क्रीतार्थस्तु लुप्तयोः प्रत्ययोः सतोः अपि भवत्येव खलु। पुनः क्रीतान्तार्थात् पुनः तेन क्रीते इत्यस्मिन् अर्थे ठञ् प्रत्ययः अत्र विधीयते द्विशूर्प इति शब्दादेव। किं स्वारस्यम् वा न वा इति अत्र सन्देहः जायते मूले। तत्त्वबोधिनिकारः किमपि कथयति वा पश्यामः। आदौ तु पारायणं वर्तयति इत्युक्तं ततः द्विशूर्पमिति कथयति तद्धितार्थे द्विगुरयं सत्यम् अग्रे उच्यते एषा हि प्रकृतिर्लुगन्तान्न भवति इति एषा हि प्रकृतिर्लुगन्ता न भवति इति संख्यापूर्वपदात् अपि अस्मात् शूर्पादयन्नतरस्यामिति प्राप्तस्य अयः ठञः वा अध्यर्थपूर्वति लुक् अङ्गीक्रियते लुक् भवति। सम्यक् कथयति द्वैशौर्पिकं परिमाणान्तस्य इत्युत्तरपदवृद्धिः कथयति ठञः द्विगुं प्रति निमित्तकत्वाभावः लुगभावः इति। यद्यपि अध्यर्थपूर्वद्विगुर् इति सूत्रे द्विगोः परस्य आर्हीयस्य लुगित्येव मूले व्याख्यास्यते तथापि द्विगोर्निमित्तस्य इति व्याख्येयमेव अन्यथा अत्रैव ठञो लुक् स्यात्। एतच्च अध्यर्थ इति सूत्रे स्फुटीकरिष्यते नाम अध्यर्थपूर्वद्विगोर्लुग् समासे इत्यत्र स्फुटीकरिष्यते। अस्तु कदाचित् अध्यर्थपूर्वद्विगोर्लुग् इत्यत्र यः विचारः अस्ति तं विचारं पठित्वा अत्र सन्देहनिवृत्तिः स्यात् इति मम भाति। मम शङ्का तु अत्र का अस्ति इति चेत् पश्यन्तु आदौ द्वाभ्यां नाम प्रत्युदाहरणारम्भः कृतः किम् अलुकि इति किम् इत्युक्त्वा नाम यत्र लुक् भवति तत्र तदन्तात् तदन्तग्रहणं न भवति प्रत्ययविधानाय इति खलु। तर्हि तत्र आदौ द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पम् इति साधितं वा न वा? द्विशूर्पेण क्रीते शूर्पादञ् इति मा भूत् नाम शूर्पादयन्नतरस्याम् इत्यनेन सूत्रेण ऐ अपि च ठञ् इति न भवेत्। कुतः? यतोहि द्वाभ्यां शूर्पाभ्यां क्रीतम् इत्यत्र शूर्पादयन्नतरस्याम् इत्यनेन तदन्तात् शूर्पशब्दात् आदौ यः ऐ अपि च ठञ् भवति तस्य अध्यर्थपूर्वद्विगोर्लुग्संज्ञायाम् इत्यनेन लुग् भवति इति खलु वा न वा? ततः द्विशूर्प इति शब्दः यः साधितः तस्मात् पुनः द्विशूर्पेण क्रीतम् इत्यस्मिन् अर्थे शूर्पादयन्नतरस्याम् इत्यनेन ठञ् न भवतु इति उच्यते। ठञ् अपि च ऐ न भवतु इति उच्यते। का अपेक्षा एवं वक्तव्यस्य? द्विशूर्पमिति शब्दं भवन्तः साधयन्तः सन्त्येव आदौ व्याख्यात्रापि स एव क्रमः खलु उक्तः। तद्धितार्थे द्विगुरयं न पुनः बालमनोरमव्याख्यातारं पश्यन्तु तद्धितार्थे द्विगुरयं तद्धितप्रकृतिभूतः शब्दो न लुगन्तः। अस्तु तद्धितप्रकृतिभूतः शब्दः लुगन्तः नास्ति अङ्गीक्रियते कथयति अतः संख्यापूर्वदत्वात् शूर्पान्ताद् अन्यतरस्यां शूर्पान्ताद् अस्मात् शूर्पादन्यतरस्याम् इति प्राप्तस्य अयः ठञः वा अध्यर्थ इति लुक् प्राप्तस्य नाम तत्र विहितः एव भवति ततः परमेव तस्य लुक् भवति खलु अङ्गीक्रियते। अयं यः द्विशूर्पशब्दः सिद्धः सः लुगन्तः अस्ति तदपि अङ्गीक्रियते। लुगन्तः अस्ति इति कृत्वा ततश्च तस्मात् क्रीते अर्थे तर्हि पूर्वमपि क्रीतार्थः एव अस्ति खलु किं द्वाभ्यां शूर्पाभ्यां क्रीतं
पूर्वमपि अस्मिन्नेव अर्थे शूर्पादयन्नतरस्याम् इत्यनेन भवद्भिः ऐ अपि च ठञ् कृतः खलु। पुनः तस्मिन्नेव अर्थे शूर्पादयन्नतरस्याम् इत्यनेन ऐ अपि च ठञ् इति कर्तव्यस्य अपेक्षा का इति मम प्रश्नः अत्र। वा न वा? लुकि सति तदन्तग्रहणाभावादित्यर्थः। नाम लुकि सति तदन्तग्रहणं न भवति इत्युच्यते। नाम पूर्वं लुक् नास्ति, अतः तदन्तादपि ऐ ठञ् प्राप्तौ तयोः लोपः कृतः। अधुना लुगन्तता अस्य वर्तते, पुनः लुगन्तात् अस्मात् ऐ ठञौ न भवतः इति अत्र उच्यमानं वर्तते। यत् लुगन्तत्वं तस्य सम्पन्नं खलु, अपि तु ठञ् एव भवति, परन्तु पुनः यः ठञ् विधीयमानः वर्तते तस्य अपेक्षा अस्ति वा इति। कदाचित् द्विशौर्पिकम् इति रूपम् अपेक्षितम् इति कृत्वा पुनः अत्र तेन क्रीतम् इत्यनेन औत्सर्गिकः ठञ् विधीयते, अतः द्विशौर्पिकम् इति रूपं ठया सिद्ध्यति, न तु शूर्पादयन्नतरस्याम् इत्यनेन सिद्ध्यति। तर्हि ठयापि यदि साध्यते तर्हि तत्र तेन क्रीतम् इत्यनेन यः ठञ् विधीयमानः वर्तते तत्र किम् अयं नियमः नोपतिष्ठते वा? संख्यापूर्वपदानां तदन्तग्रहणं प्राग्वतेरिष्यते तच्चालुकी इति, न वा? तत्रापि अस्य नियमस्य उपस्थितिः तर्हि स्यात्। यथा द्विशूर्प् इति शब्दः यः सिद्धः वर्तते सः तेन क्रीतम् इत्यनेन सह यः ठञ् विधेयः तस्य ठञः कृते अपि लुगन्तः एव खलु। अपि च इतः ऊर्ध्वं संख्यापूर्वपदानाम्, इतः ऊर्ध्वं नाम क्व यावत्, वा न वा? इतः ऊर्ध्वं नाम क्व यावत्। तत्र पारायणं तुरायणं चान्द्रायणं वर्तयति 270तमं सूत्रं भवति। शूर्पादयन्नतरस्याम् इति सूत्रं तु ततः अपि पूर्वं भवति, 28तमं सूत्रं भवति। अतः ततः आभ्यन्तरे अपि एषः नियमः तत्रापि प्रवृत्तः भवत्येव खलु। संख्यापूर्वपदानां तदन्तग्रहणं प्राग्वतेरिष्यते तच्चालुकी। अतः पुनः यद्भवद्भिः तेन क्रीतम् इत्यत्र प्रत्ययः विधीयमानः वर्तते ठञ्, तस्य प्रत्ययस्य विधानायापि इदं वार्तिकं कुतः न प्रवर्तते? अलुकि सति तस्य अलुक्त्वं तु तथापि वर्तते खलु, यतः तत्र प्रत्ययः कश्चन लुप्तः वर्तते। आम्, तत्र एकं समाधानं वक्तुं शक्नुमः। तेन क्रीतम् इत्यनेन शूर्पशब्दात् ठञ् अथवा ऐ न उक्तः, तत्र तु शब्दग्रहणं नास्ति, वा न वा? प्रायः इदमेव समाधानम् अत्र वर्तते। तेन क्रीतम् इत्यत्र शब्दग्रहणं किमपि नास्ति, अत्र तु शूर्पशब्दस्य ग्रहणं कृतं वर्तते। एवं खलु। अतः तत्र शूर्पान्तात् ऐ ठञौ कुतः न भवतः इति चेत् तत्र पूर्वम् अलुक् जातः भवति इति। अपि च एकवारं नाम द्वाभ्यां शूर्पाभ्यां क्रीतम् इत्यस्मिन् अर्थे एकवारम् ऐ ठयोः लुकि सति पुनः ततः शूर्पादयन्नतरस्याम् इति कुतः उद्भावनीयः इति चेत् द्विशौर्पिकम् इत्यपि प्रयोगः अपेक्षितः इत्येतदर्थम् इति मम भाति। तत्र ऐ अपि च ठञ् इत्येतौ न भवतः, किन्तु ठञ् एव भवति। तत्र तु शूर्पशब्दस्य ग्रहणाभावात् औत्सर्गिकः ठञ् भवितुम् अर्हति। तेन क्रीतम् इति, द्विशूर्पेण क्रीतम् इति। अतः एतस्य द्विशौर्पिकम् इति अपेक्षितस्य रूपस्य साधनाय इदं सर्वमपि अत्र विचार्यमाणम् अस्ति इति मम भाति। तथापि भवन्तः सुधीयः श्रोतारः अत्र यदि वैशिष्ट्यं किञ्चन पश्यन्ति तर्हि अवश्यमेव कृपया मामपि बोधयन्तु, सूचयन्तु इति प्रार्थये। अथवा गच्छता कालेन अग्रे यद्विवरणम् आगमिष्यति सूत्रेषु तेषां पठनसमये वा वयम् अत्र स्पष्टतां प्राप्नुयाम इति अहं विभावयामि। सद्यः अग्रिमं सूत्रं प्रति प्रविशामः। मया तु यावच्छक्यमत्र बुद्धिश्रमः कृतः।
परन्तु पूर्णतया आत्मसन्तुष्टिः या भवति सा नास्ति। सा कदाचित् पश्चात् गच्छता कालेन भवेत्। अस्तु, पश्यामः। भवति कदाचित् शास्त्रस्य अध्ययनसमये इत्थमपि भवति। न, तत्र तु निश्चयेन अङ्गीकरोमि। अस्माकं मम एव तत्र अवगमनस्य न्यूनता अस्ति अत्र विषयस्य। तत् कदाचित् अग्रिमाणां विषयाणां पठनेन स्पष्टतां प्राप्नुयात्। परन्तु ये शङ्कायाः अवसराः आसन् ते मया भवतां पुरतः उपस्थापिताः एव। तथापि अत्र वयं कदाचित् कालान्तरे वा अग्रे तादृशः सन्दर्भः एतत् तुल्यः यदि उपस्थितः भवति तत्र निश्चयेन स्पष्टतां करिष्यामः। यदि न भविष्यति तर्हि तु चिन्तनीयमिदम् इत्येव अहं कथयित्वा सद्यः अग्रिमं सूत्रं प्रति प्रविशन्नस्मि। अग्रिमं सूत्रं भवति अर्धात् परिमाणस्य पूर्वस्य तु वा इति। इदं सूत्रमपि सप्तमाध्यायस्थमेव वर्तते, साप्तमिकमेव वर्तते। तत्र प्रथमं पदं वर्तते अर्धात्। पञ्चमी विभक्तेः एकवचनान्तं पदमिदं भवति। परिमाणस्य षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तं च तद् भवति। पूर्वस्य इत्यपि षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। तु इति अव्ययपदं भवति। वा इत्यपि अव्ययपदं भवति। इदं च पुनः अवधानं कुर्वन्तु। सप्तमाध्यायस्य तृतीयपादस्य षड्विंशतितमं सूत्रं भवति। प्रकृते व्याख्याता कथयन्नस्ति परिमाणान्तस्य इत्यस्मात् उत्तरम् इदं सूत्रम्। परन्तु परिमाणान्तस्य संज्ञाषाणयोः इति तु सूत्रं सप्तदशं सूत्रं वर्तते। आम्, उत्तरत्वं नाम अव्यवहितोत्तरत्वम् इत्येव न, मध्ये अन्यानि अपि सूत्राणि स्युः। ततः परतः अग्रे क्वचित् गत्वा इदमपि सूत्रं षड्विंशतितमं सूत्रं वर्तते इति भावः। अस्तु, अस्य सूत्रार्थः मूले उक्तः वर्तते, परन्तु कथमयं सूत्रार्थः लब्धः इति एतदर्थं तत्र वयम् अत्र किं किम् अनुवर्तते तत् पश्यामः। प्रकृते उत्तरपदस्य इति अधिकारः लब्धो भवति। अङ्गस्य इत्यपि अधिकारः अत्र आयाति। मृजेर्वृद्धिः इति सूत्रात् वृद्धिः इत्यनुवर्तते। अचोण्यणिति इति समग्रमपि सूत्रमायाति। तद्धितेषु चामादेः अपि च किति च इत्यस्मात् किति च इति सूत्रमपि अत्र लभ्यते। सूत्रार्थं पश्यन्तु मूले। अर्धात् परिमाणवाचकस्य उत्तरपदस्य अर्धात् परिमाणवाचकस्य उत्तरपदस्य आदेः अचः वृद्धिः, नाम आदेः अचः वृद्धिः भवति। पूर्वस्य तु वा, नाम पूर्वपदस्य तु वा पूर्वपदस्य तु विकल्पेन भवति। वा अर्थात् विकल्पेन भवति। तत् सूत्रे एव अस्ति, पूर्वस्य तु वा। अग्रे उच्यते ङिति किति च। ङित् प्रत्ययः परतः भवति, अथवा णित् प्रत्ययः अथवा कित् प्रत्ययो वा परतः यदि भवति तर्हि इति भावः। सम्यक्। ततः प्रकृते तत्र उदाह्रियते। तर्हि अवधानम् अत्र कर्तव्यम्। उत्तरपदस्य आदेः अचः वृद्धिः भवति, पूर्वपदस्य आदेः अचः तु विकल्पेन वृद्धिः भवति इति स्मर्तव्यम्। अर्धशब्दात् परिमाणवाचकः शब्दः अत्र परतः अपेक्षितः इत्यपि स्मर्तव्यम्। उदाहरणद्वयं दत्तम्। अर्धद्रोणेन क्रीतम् अर्धद्रौणिकः आर्धद्रौणिकः इति रूपद्वयम्। समीचीनम्। तर्हि अर्धद्रोणेन क्रीतम् इत्यस्मिन् अर्थे अर्धद्रोण इति शब्दात् एवं खलु,
तत्र आम् प्राग्वतेष्ठञ् इत्यनेन ठञ् प्रत्ययः भवति। तेन क्रीतम् इत्यस्मिन् अर्थे व्याख्याता कथयन्नस्ति पश्यन्तु। द्रोणशब्दस्य निष्कादित्वेऽपि द्रोणशब्दः निष्कादिगणे पठ्यते। निष्कादिगणे पठितत्वेनापि असमासग्रहणात् नठक् एवं खलु पूर्वं तत्र आम् तत्र नाम परमनैष्किकम् इति रूपं साधितं खलु। तत्र असमासे निष्कादिभ्यः सत्यं सत्यं निष्कादिगणः पूर्वं पठितः अस्माभिः। निष्कादिगणे द्रोणशब्दः पठितः समीचीनम्। असमासग्रहणात् नाम सूत्रे असमासे इति ग्रहणं कृतम्। अतः नठक् नाम ठक् प्रत्ययो न भवति। एवं खलु ठक् प्रत्ययस्तु निष्कादिभ्यः एव, परन्तु परिमाणान्तः यः शब्दः वर्तते द्रोणशब्दः परिमाणवाचकः, अर्धद्रोणः परिमाणान्तवाचकः, परिमाणशब्दान्तः वा कथयति, किन्तु ठञ्येव, परन्तु अत्र ठञ् प्रत्ययः एव भवति इत्यर्थः। कितिञ् च स्वरे भेदः भवति। इति सति अत्र स्वरः प्रवर्तते भिन्नः, स्वरे भेदः भवति। एवं खलु। तर्हि का स्थितिः आगता तत्र अर्धद्रोण ठञ् तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः प्राप्यमाणा आसीत्, परन्तु अर्धात् परिमाणस्य पूर्वस्य तु वा इत्यनेन सूत्रेण पूर्वपदस्य तत्र विकल्पेन वृद्धिः, उत्तरपदस्य तु नित्यतया वृद्धिः भवति। पूर्वपदादेश्च अर्थात् पूर्वपदादेः विकल्पेन वृद्धिः, उत्तरपदादेस्तु नित्यतया वृद्धिः। अतः अर्धद्रौणिक नकारोत्तरवर्तिनः अकारस्य लोपः अर्धद्रौणिक सुप्रत्ययः सस्य सुस्थाने अं पूर्वरूपादिकं च विधाय अर्धद्रौणिकम् इति रूपं सिद्धं भवति। एवञ्च यत्र पूर्वपदस्य वृद्धिः पूर्वपदादेरपि वृद्धिः भवति, उत्तरपदादेरपि वृद्धिः भवति, तत्र तु आर्धद्रौणिक अर्थात् यस्य चैतन्येन णकारोत्तरवर्तिनः अकारस्य लोपो खलु भवति। अतः आर्धद्रौणिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति आर्धद्रौणिकः इति प्रयोगः तत्र सिद्धः भवति। आर्धद्रौणिकम् इति नपुंसकलिङ्गे वर्तते। अस्तु समीचीनम्। आम् तर्हि अस्मिन्नेव क्रमे अत्र कश्चन विशेषः अग्रे अपि वर्तते उच्यमानः। आम् अग्रिमं सूत्रं वर्तते, तस्य एतेन सूत्रेण सम्बन्धः वर्तते, परन्तु कश्चन निषेधः वर्तते अग्रे तावदेव। भवतु सूत्रं वर्तते अग्रे। आम् गतसूत्रे तु एतावानेव विशेषः वर्तते। गतसूत्रे नाम अर्धात् परिमाणस्य पूर्वस्य तु वा इत्यत्र। अग्रे सूत्रं वर्तते नातः परस्य इति। तत्र सूत्रे प्रथमं पदं भवति न इति अव्ययपदं भवति। अतः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। परस्य इति अपि पर इति शब्दस्य षष्ठ्यन्तं नाम षष्ठीविभक्तेः एकवचनान्तं भवति। समीचीनं। तत्र उत्तरपदस्य इत्यस्य अधिकारो भवति, अङ्गस्य इत्यस्यापि अधिकारः वर्तते, अर्धात् परिमाणस्य पूर्वस्य तु वा इति सूत्रात् इति समग्रमपि सूत्रम् अनुवर्तते। मृजेर्वृद्धिः इत्यतः वृद्धिः, अचुङ्यणिति तद्धितेषु चामादेः किति च इति इमानि सर्वाणि अपि सूत्राणि अत्र अनुवर्तन्ते। समीचीनम्।
ततः पश्यन्तु, सूत्रार्थं पश्यन्तु किं कथयति। व्याख्याता किं कथयति? आदौ नादः परस्य नातः परस्य परिमाणाकारस्य इति मूले पश्यन्तु। अर्धात् परस्य नाम पूर्वपदत्वेन तु अत्र अर्धशब्दः एव भविष्यति। अर्धात् परस्य परिमाणाकारस्य नाम परिमाणभूतस्य अकारस्य इत्यर्थः। नाम परिमाणवाचकः यः शब्दः तस्य अकारस्य इत्यर्थः। अयम् अर्थः कुतः लब्धः? अतः, न अतः परस्य। परिमाणम् आकारः यस्य इति अर्थः न अत्र। परिमाणवाचकस्य यः आकारः तस्य परिमाणाकारस्य इति भावः। समीचीनं। परिमाणाकारस्य वृद्धिर्न, नाम वृद्धिः न भवति। समीचीनं। पूर्वपदस्य तु वा, पूर्वपदं यद् वर्तते तस्य तु विकल्पेन वृद्धिः भवति ङिदादौ। ङिति णिति किति च परतः इति भावः। समीचीनम्। अतः अत्र एवं रीत्या अस्माभिः सूत्रार्थः ज्ञातव्यः भवति। सम्यक् अवधानं कर्तव्यम्। अर्धात् परस्य परिमाणवाचकस्य यः अकारः तस्य वृद्धिः न भवति। पूर्वपदस्य तु विकल्पेन वृद्धिः भवति। तर्हि अत्र पूर्वपदस्य नाम अर्धशब्दस्य तु विकल्पेन वृद्धिः भविष्यति। परतः यः वर्तते परिमाणवाचकः शब्दः तस्य यः आदिः स्वरः अकारः तस्य वृद्धिर्न भवति इति भावः। तस्य वृद्धिः न भवत्येव इति उदाह्रियते। अर्धप्रस्थिकम्, आर्धप्रस्थिकम् इति उदाहरणद्वयं वर्तते। सम्यक्। गतसूत्रेण प्रकृते पूर्वपदस्य तु विकल्पेन वृद्धिः प्राप्ता, उत्तरपदस्य च नित्यतया वृद्धिः प्राप्ता। प्रकृते पूर्वपदस्य तु तथैव विकल्पेन वृद्धिरेव क्रियते पूर्वपदादेः। उत्तरपदादेः अकारवर्णः यदि तर्हि तस्य वृद्धिरेव न भवति इत्युच्यते एतेन सूत्रेण। अवगम्यते किल? एवं मया अपि अवगम्यते। अस्तु, किं कथयति अग्रे? परिमाणवाचकावयवस्य अकारस्य इत्यर्थः। सा च स्पष्टता मया कृता एव। व्याख्यात्रा अपि उक्तं यद् तदपि अस्माभिः पठितं। पूर्वस्य तु वेति अग्रे पश्यन्तु। पूर्वपदस्य आदेः अचस्तु वृद्धिर्वा इत्यर्थः। नाम तस्य आदेः अचस्तु वा अर्थात् विकल्पेन वृद्धिः इत्यर्थः। सम्यक्। तत्र प्रत्युदाहरणं व्याख्याता अग्रे कथयन्नस्ति। उदाहरणविषये वयं चर्चां कर्तुं शक्नुमः। उदाहरणमस्ति अर्धप्रस्थिकम् इति। तर्हि पूर्वपदस्य यस्मिन् पक्षे वृद्धिः न भवति, पूर्वपदादेः, अत्र पूर्वपदं किम्? अर्ध। वस्तुतः विग्रहः कथमत्र? अर्धप्रस्थेन क्रीतम् इति विग्रहः अत्र। अर्धप्रस्थिकेन क्रीतम् इति वस्तुतः नैव अर्धप्रस्थेन क्रीतम् इत्येव अत्र विग्रहः। अत्र तदेव प्रकृते अपि प्राग्वतेष्ठञ् इत्यनेन सूत्रेण ठञ् प्रत्ययः भवति। अर्धप्रस्थठञ्। तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः प्राप्ता भवति। परन्तु प्रकृतसूत्रेण तस्य पूर्वपदम् अत्र यद्वर्तते तस्य विकल्पेन वृद्धिः भवति। उत्तरपदस्य तु वृद्धिः निषिध्यते एव। यतः उत्तरपदस्य आदिः अच अस्ति। नातः अकारस्य तु उत्तरपदस्थस्य न, नाम उत्तरपदस्य आदेः न इत्युच्यते। अतः तत्र ठञ् परतः इकादेशः यस्मिन् पक्षे पूर्वपदस्य अर्ध इत्यस्य वृद्धिर्न भवति, उत्तरपदस्य तु न सर्वथा भवति, तत्र अर्धप्रस्थ इक अर्धप्रस्थिक सुप्रत्ययः पूर्वरूपादिकं च विधाय अर्धप्रस्थिकम् इति रूपं सिद्धं भवति।
यत्र तु पूर्वपदस्य वृद्धिः भवति उत्तरपदस्य तु न सर्वथा भवति, यथा उत्तरपदस्य तु निषेधः कृत एव वर्तते, अर्थात् उत्तरपदादेः तु सर्वथा निषेधः कृत एव वर्तते, तत्र तु आर्धप्रस्थिकम् इति रूपं सिद्धं भवति। सम्यक्। अत्र यानि प्रत्युदाहरणानि तेषां विषये वयम् अग्रिमे पाठे द्रक्ष्यामः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमे तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य द्वितीयः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।